नमस्ते प्रिय प्रेक्षकाः। अत्र वेदव्यास विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 34तमः श्लोकः अहमत्र पठामि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते। अथ श्लोकस्य पदच्छेदः। अकीर्तिं च अपि भूतानि कथयिष्यन्ति ते अव्ययां सम्भावितस्य च अकीर्तिः मरणाद् अतिरिच्यते। अथ श्लोकस्य अन्वयः। अपि च भूतानि ते अव्ययाम् अकीर्तिं कथयिष्यन्ति सम्भावितस्य अकीर्तिः मरणाद् अतिरिच्यते च। अथ श्लोकस्य सारांशश्च। यदि त्वं धर्मयुद्धात् प्रतिनिवर्तसे तर्हि जनाः तव शाश्वतम् अपकीर्तिं च वदिष्यन्ति। धर्मात्मा शूरः प्रभृति क्षत्रियगुणैः समन्वितस्य तव अपकीर्तेः उपरि मरणमेव वरं भविष्यति। धन्यवादः।